श्रीमद् रामायणे युद्धकाण्डे पंचमः सर्गः। सा तु नीलेन विधिवत् स्वरक्षासु समाहिता, सागरस्योत्तरे तीरे साधुसेना निवेशिता। मैन्दश्च द्विविधश्चोभौ तत्र वानरपुङ्गवौ, विचेरतुश्च तां सेनां रक्षार्थं सर्वतो दिशम्। निविष्टायां तु सेनायां तीरे नदनदीपतेः, पार्श्वस्थं लक्ष्मणं दृष्ट्वा रामो वचनमब्रवीत्। शोकश्च किल कालेन कश्चता ह्यपगच्छति, मम चापश्यतः कान्ता महान्यहानि वर्धते। न मे दुःखं प्रिया दूरे, न मे दुःखं कृतेति वा, एतदेवानुशोचामि वयोस्याख्यति वर्तते। वाहि वातयतः कान्ता तां स्पृष्ट्वा मामपि स्पृशाम्, त्वयि मे गात्र संस्पर्शश्चन्द्रे दृष्टिसमागमः। तन्मे दहति गात्राणि विषं पीतमिवासये, हानाधीति प्रिया सा मां क्रियमाणा यदब्रवीत्। त्वद्वियोगीन्धनवता तश्चिन्ता विपुलार्चिषा, रात्रिं दिवं शरीरं मे दह्यते मदनाग्निना। अवगार्ह्यार्णवं स्वप्स्ये सौमित्रे भवता विना, कथंचित् प्रज्वलन् कामस्तमां सुप्तं जले दहेतु। बह्वेतत्कामयानस्य शक्यमेते न जीवितं, यदहं सा च वामोरु रेखां धरणिमाश्रितौ। केदारस्यैव केदारस्योदकस्य निरोधकः, उपस्नेहेन जीवामि जीवन्तीं यशृणोमि ताम्। कथानु खलु शुश्रोणीं शतपत्रायते क्षणां, विजित्य शत्रुं द्रक्ष्यामि सीतां स्थितामिव स्त्रियम्। कथानु चारुबिम्बोष्टं तस्याः पद्ममिवाननम्, ईषदुन्नं यस् पास्यामि रसायनमिवातुरः। तस्यास्तु संघातौ पीनौ स्तनौ तालफलोपमौ, कथानु खलु सोत्कम्पौ श्लिष्यन्त्या मां भजिष्यतः। सा नूनमसितापाङ्गी रक्षो मध्य गता सती, मन्नाथा नादहीनेव त्रातारं नाधिगच्छति। कथं जनकराजस्य दुहिता सा मम प्रिया, राक्षसी मध्यगा सेते स्नुषा दशरथस्य च। कथा विक्षोभ्य रक्षांसि सा विधूयोत्पतिष्यति, विधूय जलदान् नीलान् शशिरेखासरस्विव। स्वभावतनुका नूनं शोकेनानशनेन च, भूयस्तनुतरा सीता देशकालविपर्ययातु। कथानुराक्षसीन्द्रस्य निधायो रसिसायकान्, सीतां प्रत्याहरिष्यामि शोकमुत्सृज्य मानसम्। कथानु खलु मां साध्वी सीता सुरसुतोपमा, शोत्कण्ठा कण्ठबालं व्यमोक्ष्यत्यानन्दजं पयः। कदा शोकमिमं घोरं मैथिली विप्रयोगजम्, सहसा विप्रमोक्ष्यामि वासश्लुक्लेतरं यथा। एवं विलपतस्तस्य तत्र रामस्य धीमतः, दिनक्षयार्मन्दरुचिर्भास्करोस्तमवागमतु। आश्वासितो लक्ष्मणेन रामः सन्ध्यामुपासतां, स्मरन् कमलपत्राक्षीं सीतां शोकाकुलीकृतः। इति श्रीमद् रामायणे युद्धकाण्डे पंचमः सर्गः।